ఓం శ్రీమాత్రే నమః. క్రోధభట్టారక శ్రీ దుర్వాసో మహర్షి విరచిత ఆర్యాద్విశతము. వందే గజేంద్రవదనం వామాంకరూఢవల్లభాశ్లిష్టం కుంకుమపరాగశోణం కువలయనిజారకోరకాపీడం సజయతి సువర్ణశైలః सकलजगच्चक्रसङ्घटितमूर्तिः काञ्चननिकुञ्जवाटी कन्दळदमरी प्रपञ्चसङ्गीतः हरिहयनैरुतमारुता हरितामन्तेष्वस्थितं तस्य विनुमस्सानुद्रितयं विधिहरिगौरी सविष्टपप्राकारं मध्ये पुनर्मनोहरा रत्नरुचिस्तबकरञ्जितदिगन्तम् उपरि चतुश्शतयोजना मुत्तुङ्गं शृङ्गपुङ्गवमुपासे तत्र चतुश्शतयोजना परिणाहं देवशिल्पिना रचितं नानासालमनोज्ञं नमाम्यहं नगरमादिविद्यायाः प्रथमं सहस्रपूर्वा षट्शत्सङ्ख्यकयोजनं परितः वलयीकृतस्वगात्रं वरणं शरणं व्रजामि ययोरूपं तस्योत्तरे समीरणा योजनदूरे तरङ्गितच्छायः घट्टयतु मुदं द्वितीयो घण्टास्वनसारनिर्मितः सालः उभयोरन्तरसीमन् उद्दामभ्रमररञ्जितोदारम् उपवनमुपास्महे वयम् उररीकृतमन्दमारुतस्यन्दम् आलिङ्ग्य भद्रकाली आसीनस्तत्र हरिशिलाश्यामम् मनसि महाकालो मे विहरतु मधुपानविभ्रमन्नेत्रः तार्तीको वर्णः तस्योऽन्तरसीं निवातयोजनतः ताम्रेण रचितमूर्तिः तनुतादा चन्द्रतारकं भद्रम्।